श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भावन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना
अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि
नमस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु
नमस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थाना करिष्यामि कार्यसिद्धि भवन्तु
पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्ते अस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थानं करिष्यामि कार्यसिद्धि
तस्य श्रीराम पूजते प्रस्थाना करिष्यामि कार्यसे।